ఆజ్ పాన రామరక్షలా కృయ్య శ్రూవాత్ీరామరక్షత్రలా శ్రీగణేషాయ నమ ఓం అయ్య శ్రీరామరక్షాస్తోత్రమంత్రయకౌష గురు శ్రీ శ్రీ సీతారామచంద్రోదేవత అనుష్ఠుందా సీతీమ కీలకం శ్రీరామచంద్ర ప్రీతీ రామరక్షాస్తోత్ర జపే వినియోగ అనబాహు ధృతశ పద్మాసనస్తం रीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूरसीतामुखकमलमिलल्लोचनं नीडदाभं नानालङ्कारदीप्तं दधमुदटा मण्डलं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसा महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकी लक्ष्मणोपेतं जटा मुकुटमण्डितं सासितुरधनुर्बाणं पाणिं नक्तं चरान्तकं स्वलीलया जगत्रातु माविर्भूतं मजं विभुं रामरक्षा पठे प्राज्ञः पापज्ञे सर्वकामदां शिरोमे राघवक् पातु बालं दशरथात्मज कौशल्ययो दृशौ पातु विश्वामित्रप्रियश्रुतिघ्णं पातुमकत्रातां मुखं सौमित्रिवत्सलम् चिह्वाविधि पातु कण्ठं भरत वन्दितः स्कन्दो दिव्यायुधपातु भुजो भग्नेशकामुखः करौसी तापति पातु रुदनं नाभिद्राशय सुग्रीवेशकटिपातु शक्तिने हनुमत्प्रभु ऊरू रघोत्तमं पातु रक्षकुलविनाशकुरु जानुनीसेतुकृत् पातु जङ्गे दशमुखान्तका पाद बी पीछन श्रीद पात रापुएताम बनोपेता रक्षा सुखृतिपे सचरायु सुखी पुत्री विजये विनिभ पाताल भूतलव्यम चारिणश्शदमचारिण न दुष्टि शक्स रक्षित राम राम भद्रेतिमचंद्रेतीवास्मर न नरो न लिप्तते पापैर्मुक्ति मुक्ति चिंदती जगद्देत्रेकमंत्रेण रामनारक्षित ना यकंठे धारे तस्कर सिद्धिया वज्रों पहिंजरों योराम कवचम स्मरे अब वहताद्य असरवत्र लब्धेजे मंगलम आदिश्चवान न धास्वप्ने राम रक्षामी मां मरहत था के दवान प्रातः प्रभु दोब्धो दो कौशिका हां आराम अकल्प भूखाना विराम सकलां पराम अभिरामस्त्रीलोकानाम सीमासनप्रभु तरुणों रूप संपन्नों सुकमारों महाबलों కలమౌలాసినో తాపసో బ్రహ్మచారిణో పుత్రో దశరథ సేతో భ్రారో రామలక్ష్మణో శరణ్యసర్వర్వసే సర్వనుషుత వృక్షకుల నిహన్రో త్రాయత రఘుత్తమ ఆసనుషావు సంగసంగినో రక్షణాయ మమ రామలక్ష్మణా వగ్రతపతి సదైవ గచ్చత సకవచీ ఖడ్గే చాప బాడోదనైవచ్చన్మోరథోస్మాకం రామ పా रामो दाशरथीशूरो लक्ष्मणानुचुरो बलिकाकुस्थपुरुषपूर्णकौसल्ययोरघोत्तमं वेदान्तवेद्यो यज्ञेशः पुराणो पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपत् नित्यं मद्भक्तश्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राग्नोति न संशयः रामं दूर्वादरश्यामं पद्माक्षं तीतवाससम् सुमन्ति नामभिर्दिव्यते संसारिनो नरः रामं लक्ष्मणपूर्वजं रघुवरं पी सीतापतिं सुन्दरं चाकुस्थं कुरुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्ति वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः श्रीराम राम रघुनन्दनराम राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणकर्कश राम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृणां श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र सर्वस्वं मे रामचन्द्रो नान्यं जाने दैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामि तु जनकात्मजः पुरुतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मार्ततुल्यवेगं दितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं बाणर्यूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् आपदामभहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवबीजानां वर्जनं भर सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमनि सदा विजयते रामं रमेशं भजे रामेणाभितानिशाचर्जमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तले सदा भवतु मे भो राम मामुर राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं श्रीसीतारामचन्द्रार्पणमस्तु अतः <laughs> भोग्या मारुस्तोत्र ीमरूपी महारुद्रा वज्रहनुमान मारुती वनारी अञ्जनी सूता रामदूता प्रवञ्जना महाबली प्राणदाता सकला उठवि बले सौख्यकारी दुःखहारी दूतवैष्णवगायका दीनाथा हैकरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथ जगन्नाथा प्राणनाथा पुरातना पुण्यवंता पुण्यशीला पावणा परि ध्वजांगे उसे बाहू वावेश लुटला पोले कालाग्नि काल रुद्राग्नि देखता कापति भय ब्रह्मांडे मईले नैनो वे दंतंग नेत्राग्नि ज्वाला उच्चते मुरडिले माथा किजटे कुंडले बरी सुवर्ण कटिका सोटी घंटा किंकिन नागरा ठकारे पर्वताय ऐसा टका सड़ पात्र चपलांग पाहता मोटे ते परी कोटीच्या कोटी, कोटी उड्डाणे झे पावे उत्तरे कले वंद्राद्री सारी मंद्रात्री क्रोधे उत्पाटीला बळे। पाटील मागती नेला लागेला मनोगती मनासी ताकिले मागे गतीसी तुळ नानसे अनुपासो नि ब्रह्मांडाय वडा होत जात असे तयासी तुळना कोठे मेरू मंदार धाकुटे ब्रह्माण्डा भोवते वेडे वज्रपुच्छे कुरु शके तया से तुळनाकै चि ब्रह्माण्डी पाहतानसे आरखिले डोळा ग्रासिले सूर्यमण्डला वाडता वाडता वाडे भेदि शून्यमण्डला धनधान्य पशुवृद्धि पुत्रपोत्री समग्रहे पावतिरूपविद्यादि स्तोठे करुण्या भूतप्रेतसमन्ताधिरोगिव्याधिसमस्ति नासति तुटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोकी नाफलि शोभली बरी दृढदेहो निसन्देहो संख्याचन्द्रकरागुणे रामदासीयगृहनु कपिकुलासिमण्डनु रामरूपी अन्तरात्मा दर्शने दोष नासति इति रामदासकृतं संकष्टनिरसनं मारुतिस्तोत्रं सम्पूर्णम् सीताराम अर्पण आता आपण पाहणार आहोत गणपती स्तोत्र सुरुवात करूया गणपती स्तोत्राला खूप सोपे सोपे आणि पटकन होणारे आहेत आपली ही सेवा त्यामुळे सर्वांनी रोज अवश्य ही सेवा केलीच पाहिजे आज मंगळवार आहे तर आपण देवीचे जे पाच मंत्र आहेत देह सौभाग्यम आरोग्यम देह मे परम सुखम रूपम देह जयं देहि यशो देह द्वो दर्व प्रशमन त्रैलोक्य सेखिलेरी एक अस्मद्याधि विनाशनम सर्वंगलमांगल्ये शिवे सर्वार्थ साधि शरण्ये त्रंबके गौरी नारायणी नमोस्तुते सर्व बाधा प्रशमन्न त्रैलोक्य खिलेश्वरी एकमयत्वया कार्या भस्म त्वैरी विनाशनं पुत्रं देहि धनं देहि सर्वकामाचे देहि मे रूपं देहि जयं देहि येशो देहि दिशोजोजिहि ह्या पास मंत्राचं पठन आपण नेहमी केलं तर चांगलं असते मंगळवार म्हणून आपण इतर दिवशीही वाचू शकतो तप अपन बघिय गणपति स्तोत्र श्री गणेशाय नमः नारद वाच प्रणम शिरसा देवम गौरी पुत्रम विनायकम् स्मरे नित्यं आयुः कामार्थ सिद्धये प्रथमं वक्रतुंडं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्ष गजवक्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विघटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपती द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसञ्जयपठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्या धनार्थी लभते धनं धनार। पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् જપેદ ગણપતિસ્તોત્રિર્માસે ફલં લભે સંવત્સરે સિદ્ધિંચ લે નાત્ર સંશય અષ્ટો બ્રાહ્મણેભ્યચ સમર્પે સમાર્પે વિદ્યા ભવે સર્વા ગણેશ પ્રસાદનારદપુરાણ સકટનાશન શ્રી ગણપતિ ગણપતિસ્તોત્ર સંપૂર્ણ અશા પ્રકારે આપણી જે સેવા હે ती आपली आजची सेवा झालेली आहे तर पुढच्या व्हिडिओमध्ये आपण नक्की परत ही सेवा घेऊ याच्या व्यतिरिक्त जी सेवा असते ती सेवा पण आपण घेऊया तर चला भेटूया पुढच्या व्हिडिओमध्ये श्री स्वामी समर्थ